गणेशाय नमः। श्री गुरुभ्यो नमः। श्री सरस्वत्यै नमः। संस्कृतभारती संस्कारपुस्तिका। लोभस्य परिणामः। गोपालः कश्चन कृषकः एकदा सः कुक्कुटीं प्राप्तवान्। सा प्रतिदिनम् एकं सुवर्णस्य अंडं ददाति स्म। तानि अंडानि विक्रीय गोपालः बहुधनं प्राप्तवान्। एकदा तस्य मनसि कल्पना आगता, एषा कुक्कुटी प्रतिदिनं केवलम् एकं सुवर्णाण्डं ददाति, किन्तु तस्याः उदरे तु बहूनि अंडानि सन्ति। तस्याः उदरं छित्त्वा सर्वाणि अंडानि एकवारमेव लब्ध्वा तानि विक्रीय प्रचुरं धनं प्राप्नोमि इति। एवं विचिन्त्य सः छुरिकाम् आनयति, कुक्कुट्याः उदरं कर्तयति, किन्तु उदरे एकमपि सुवर्णाण्डं न भवति। प्रतिदिनं यत् सुवर्णाण्डं लभ्यते स्म तदपि तस्य लोभेन गतम्। अतः लालसा दुःखकरी भवति। सत्यं खलु? लोभस्य परिणामः दुःखमेव भवति। धन्योऽस्मि। स्वस्ति।